येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। वृत्तौ भाष्ये तथा धातुनाम पारायणादिषु विप्रकीर्णस्य तन्त्रस्य क्रियते सारसङ्ग्रहः। इष्ट्युपसङ्ख्यानपति शुद्धगणा विवृतगूढसूत्रार्थ व्युत्पन्नरूपसिद्धिः वृत्तिरियं काशिका नाम। व्याकरणस्य शरीरं परिनिष्ठितशास्त्रकृत्यमेतावत् शिष्टः परिकरबन्धः क्रियते अस्य ग्रन्थकारेण। एतावत्पर्यन्तम् अस्माभिः तत्र षष्ठीस्थाने योगा इति सूत्रादारभ्य स्थान्यादेशभावे सूत्रकारः कथं सूत्राणि रचयति, तत्र आदेशः यः भवति सः स्थानिनः कुत्र स्यात् इत्यादि विषये अलोन्त्यस्य इत्यादि सूत्रं सर्वम् अवलोकितम् एतावत्पर्यन्तम्। इदानीम् आदेशपरस्य इति एकं सूत्रं वर्तते। अलोन्त्यस्य इति सूत्रस्य अपवादसूत्रोऽयम्। अलोन्त्यस्य इति किं वदति, सूत्रार्थः कः अलोन्त्यस्य इत्यस्य? षष्ठीनिर्दिष्टस्य यः योऽयम् आदेशः भवति प्राप्यमाणः सः अन्त्यस्य अलः स्थाने स्यात्। षष्ठीनिर्दिष्टस्य सम्पूर्णस्य मा भूत् अन्त्यस्य स्यात् इति सूत्रार्थः अलोन्त्यस्य इत्यस्य। तस्य अलोन्त्यस्य इति सूत्रस्य अयम् अपवादसूत्रः आदेशपरस्य इति। किं वदति? तस्मादित्युत्तरस्य इति परिभाषया यत्र पञ्चमी निर्देशेन कार्यं भवति तत् परस्य भवति इति। तत्र परस्य इति शब्दस्य तत्र अध्याहारः वा एवं भवति। तत्र परस्य कस्य स्यात्? परस्य आदौ स्यात् वा परस्य अन्ते स्यात् वा? परस्य इत्यस्य कुत्र स्यात् आदेशः इति चेत् तत्र आदेशः स्यात् इति अर्थः। तत्रापि किम् अलोन्त्यस्य इति परिभाषया अन्त्यस्य स्यात् इति शङ्कायां सत्यां परस्य अन्त्यस्य न भवति, परस्य आदेशः स्यात् इत्येवमर्थम् अत्र इदं सूत्रं। नाम अलोन्त्यस्य इति सूत्रम् अत्रापि प्रविष्टं। तस्मादित्युत्तरस्य इति सूत्रमेकं वर्तते। तस्मात् सूत्रात् अथवा तया परिभाषया पञ्चमी निर्देशेन विधीयमानं कार्यम् अव्यवहितस्य परस्य ज्ञेयम् इति उच्यते। परस्य ज्ञेयं साधु, परन्तु तत्र परस्य अन्त्यस्य भवति इति तत्र अलोन्त्यपरिभाषा अपि तत्र सङ्गता भवति। अलोन्त्यपरिभाषां बाधयितुम् इदं सूत्रं क्रियते सूत्रकारेण आदेशपरस्य इति। अवगतं वा? अलोन्त्यसूत्रापवादो एवं च वृत्तिं पश्यामः। परस्य कार्यं शिष्यमाणम् आदेः अलः प्रत्येतव्यम्। परस्य शिष्यमाणं कार्यं यत् कार्यं परस्य शिष्टं वर्तते, आदिष्टं वर्तते, तत् परस्य कुत्र स्यात्? आदेः अलः स्यात् इति ज्ञातव्यम् इति। परस्य कार्यं शिष्यमाणम् आदेः अलः प्रत्येतव्यम्। प्रत्येतव्यं नाम ज्ञेयम् इति। क्वच परस्य कार्यं शिष्यते? यत्र पञ्चमी निर्देशः विधीयते। परस्य कार्यं कुत्र विधीयते इति चेत् परस्य कार्यं यत्र पञ्चमी निर्देशः भवति तस्मात् इति। यत्र यत्र पञ्चमी निर्देशः भवति तस्मात् परस्य कार्यं भवति इति। नाम इदं वाक्यं किमर्थम् आरब्धं वृत्तिकारेण इति चेत् तस्मादित्युत्तरस्य इत्यस्य शेषभूतम् इदं सूत्रम् इति ज्ञापयितुम्। तस्मादित्युत्तरस्य इति सूत्रं सम्पूर्णं नास्ति, तस्य शेषभूतम् इदं सूत्रम् आदेशपरस्य इति। पञ्चमी निर्देशेन विधीयमानं कार्यम् अव्यहितस्य परस्य आदेः ज्ञेयम् इत्यर्थः।
तस्मादित्युत्तरस्य इत्यस्य शेषभूतम् इदं सूत्रं भवति। अतः इदं वाक्यं योजयति वृत्तिकारः। क्वच परस्य कार्यं शिष्यते इति चेत् यत्र पञ्चमी निर्देशः भवति, यत्र यत्र पञ्चमी निर्देशः भवति तत्र किं सूत्रं प्रवर्तितं भवति? तत्र तस्मादित्युत्तरस्य सूत्रं यत्र यत्र गच्छति तत्र आदेः परस्य इति सूत्रमपि शेषभूतं तिष्ठति। अवगतं वा? अवगतम्। अस्तु, पुनश्च तद्यथा अस्ति ईदासः इति एकं सूत्रं वर्तते। ईत् आसः, आसीनो यजते इति एकम् उदाहरणम्। एवं द्यन्तरूपसर्गेभ्योप ईत् इति एकं सूत्रं। तत्र आसः ईदासः इत्यत्र आसः इति पञ्चमी विभक्तिः, द्यन्तरूपसर्गेभ्यः इत्यत्रापि पञ्चमी विभक्तिः। अत्र पञ्चमी निर्देशः वर्तते। तत्र किं सूत्रं गच्छति? तस्मादिति उत्तरस्य इति सूत्रं गच्छति। तत्सूत्रस्य तस्मादित्युत्तरस्य इति सूत्रस्य इदम् अवयववाक्यं भवति, आदेः परस्य इति। आसीनो यजते इति ईदासः इत्यस्य उदाहरणं, द्वीपम् अन्तरीपं समीपम् इति द्यन्तरूपसर्गेभ्योप ईत् इत्यस्य उदाहरणम्। एकैकशः पश्यामः। आसीनो यजते इति अत्र धातुः कः? आस उपवेशने इति धातुः। आस उपवेशने तस्य लट्लकारे किं रूपं भवति? आस् धातोः आस्ते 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 आत्मनेपदम्। आस्ते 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 भग आसीनस्य गृहे आस्ते आस्ते भग। तत्र एकम् अस्ति खलु, आस्ते भग आसीनस्य श्लोकः अस्ति खलु, आस्ते भग आसीनस्य ऊर्ध्वं तिष्ठति किमपि। सत्यं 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 सत्यम्। एवम् अत्र आस इति धातोः कः प्रत्ययः? अयम् आत्मनेपदी धातुः। आस इति धातोः लट् प्रत्ययः भवति। तस्य लटः स्थाने शत्रुशानचो विधीयते। यतः आस् धातुः आत्मनेपदी, अतः अस्मात् धातोः लटः स्थाने शत्रुप्रत्ययः न भवति, अपि तु शानच् प्रत्ययः भवति। कुतः? आत्मनेपदी। शानच् इत्यस्य आत्मनेपदसंज्ञा केन सूत्रेण वर्तते? लटः तत् शत्रुशानच वा प्रथमा समानाधिकरणे शानच् विधीयते। परं शानच् प्रत्ययस्य आत्मनेपदसंज्ञा केन सूत्रेण? तङ्गाणावात्मनेपदम्। तङ्गाणावात्मनेपदम्। शानच् इत्यस्य किम् अवशिष्यते इति चेत् आन आन इति अवशिष्यते। तस्य आन इत्यस्य तङ् आनौ आत्मनेपदम् तङ् आनौ आत्मनेपदम् इति सूत्रेण आन इत्यस्य आत्मनेपदम् इति संज्ञा अस्ति। शानच् प्रत्ययस्य शानच् प्रत्ययस्य अनुबन्धलोपे कृते शकारः गच्छति केन सूत्रेण? तिंशित् सार्वधातुकं लषक्व तद्दिति तस्य लोपः। शकारः हलन्त्यम् इति गच्छति। किम् अवशिष्यते? आन इति। आन इत्यस्य आत्मनेपदम् इति संज्ञा वर्तते। अतः लटः स्थाने आत्मनेपदी धातुः आस्, तस्मात् परस्य लटः स्थाने आत्मनेपदसंज्ञकः आन इति। तदनन्तरं मध्ये शप् इति प्रत्ययः अपि भवति। विकरणप्रत्ययः शप्। अदादिगणे पठितः अयं धातुः आस्। अतः अदादित्वात् शपः लुक् भवति। अधिप्रभृतिभ्यः शपः इति सूत्रेण शपः लुकि कृते आस् आन इति अवशिष्यते। इदानीम् आस आन इति स्थिते ईदासः इति आसः परस्य आनः ईत् इति आदेशः भवति। ईत् आसः। आसः उत्तरस्य आनः ईत्। तत्र
अष्टाध्यायी अस्ति वा कृपया पश्यन्तु। आनेमुक् इति एकं सूत्रं वर्तते। आम् आनेमुक् इति आनेमुक् पचमानः यजमानः इति उदाहरणानि श्रुतं स्यात्। वो अदंत अंग के बाद होता है अदंत। सत्यं सत्यं सत्यं। आनेमुक् इति एकं सूत्रं वर्तते। आनेमुक् ईदासः सप्तमाध्यायस्य द्वितीयपादस्य इदं सूत्रं वर्तते। प्रायेण अन्ते अन्ते अत्यन्तम् अन्ते नास्ति, प्रायेण 80 सूत्रं वा तत्र तन्मध्ये स्यात्, 80-90 मध्ये। 82 आनेमुक् इति। तस्मात् सूत्रात् आने इति अनुवर्तते। आने आने इत्यत्र का विभक्तिः? सप्तमी विभक्तिः। सप्तमी विभक्तिः। आने परतः अकारान्तस्य अङ्गस्य मुक् इति आगमः भवति। पचमानः यजमानः इति रूपं तस्य। तस्य अनन्तरम् आनेमुक् इत्यस्य अनन्तरम् ईदासः इति सूत्रम् अस्ति वा एवं क्रमः? एवमस्ति वा? आनेमुक् इत्यस्य अनन्तरम् ईदासः। आं महोदय, आं महोदय। इदानीम् आने इति पदम् अनुवर्तते ईदासः इत्यस्मिन् सूत्रे। आने इति सप्तमी, ईत् आसः। ईत् इति प्रथमा विभक्तिः एकवचनम्, आसः इति पंचमी विभक्तिः एकवचनम्। आसः उत्तरस्य, आने परतः ईत् इति आदेशो भवति। एवं वा? आसः इति पंचमी विभक्तिः, तस्य कः अर्थः? आसः उत्तरस्य इत्यर्थः। एवं वा? एवं आने इत्यत्र सप्तमी विभक्तिः, तस्य कः अर्थः? आने परतः इत्यर्थः। आने परतः पूर्वस्य इत्यर्थः। तस्मिन् निर्दिष्टे पूर्वस्य इति। आने परतः ईकारादेशो भवति इति चेत् सकारस्य स्थाने ईकारादेशः स्यात्। आसः उत्तरस्य आनः ईकारादेशो भवति इति चेत् आन इति आकारस्य ईकारादेशः स्यात्। सप्तमी अपि वर्तते, पंचमी अपि वर्तते। आसः इति पंचमी विभक्तिः, आने इति सप्तमी विभक्तिः। अनयोर्मध्ये संघर्षः जायते। यदि पंचमी बलीयान् भवति तर्हि आनः इति आने इति सप्तम्यन्तं षष्ठ्यन्ततया विपरिणम्यते। यदि सप्तमी बलवती भवति तर्हि आसः इति पंचम्यन्तं षष्ठ्यन्ततया विपरिणम्यते। आसः स्थाने ईकारादेशो भवति, आने परतः इत्यर्थः स्यात्। तथा सति दोषः भवति। कुतः? सकारस्य स्थाने ईकारादेशे कृते इष्टरूपं न सिद्ध्यति। आसीन इति सकारस्यापि श्रवणम् इष्यते, न भवति। अतः अत्र पंचमी विभक्तिः बलवती भवति। यत्र उभयनिर्देशः भवति, सप्तमी पंचमी इति उभयनिर्देशो भवति, तत्र पंचमी निर्देशः बलीयान् भवति इति एका परिभाषा वर्तते। श्रुतमपि स्यात् पूर्वम्। उभयनिर्देशे पंचमी निर्देशः बलीयान् इति। यस्मिन् सूत्रे सप्तमी अपि वर्तते, पंचमी अपि वर्तते, तत्र कस्याः आश्रयणं करणीयम् इति चेत् पंचम्याः आश्रयणं करणीयम् इति परिभाषायाः अर्थः। उभयनिर्देशे पंचमी निर्देशः बलीयान् इति। अतः आसः इति पंचमी निर्देशः बलीयान् भवति। तदनन्तरम् आने इति सप्तम्यन्तम् आनः इति षष्ठ्यन्ततया विपरिणम्यते। आसः उत्तरस्य, आनः ईकारादेशो भवति इत्यर्थः। अथवा आनस्य, आनः इति न, आनस्य। अत्र आनः इति न, आनस्य इति भवति। आन् इत्यस्य किं भवति? ईकारादेशः। आनस्य ईकारादेशो भवति। आनस्य ईकारादेशः कुत्र स्यात्? अलोन्त्यस्य तं बाधित्वा आदेः परस्य इति सूत्रं गच्छति। आसः इति पंचमी, आने इति सप्तम्यन्तं षष्ठ्यन्ततया विपरिणमय इति। तदनन्तरं तदिदानीम् आनः विधीयमानम् ईत्वम् अथवा आनस्य विधीयमानम् ईत्वं तस्य अन्त्यस्य अलः मा भूत् इति आदेः परस्य इति परस्य आदेः हाकारस्य
किं भवति ईकारादेशो भवति अवगतं वा इदानीम् आस् तदनन्तरम् ईन इति भवति आस् ईन आसीनः आसीनः यजते अवगतं वा आं महोदय अत्र आदेशपरस्य इति सूत्रं किं कारयति अलोन्त्यस्य इति सूत्रं बाधित्वा परस्य उच्यमानं कार्यं तस्य आदेर्भवति इति प्रत्येतव्यम् इति कृत्वा तत्र आदौ तत्र आदेशम् उपस्थापयति न तु अन्त्यस्य स्थाने आसीनो यजते एवं द्वितीयम् उदाहरणं किमासीत् द्व्यन्तरुपसर्गेभ्योपईत् इति सूत्रं तस्मात् द्वीपम् अन्तरीपं समीपम् इति त्रीणि उदाहरणानि द्वीपम् अस्य विग्रहवाक्यं किम् द्विर्गताः आपः अस्मिन् इति बहुव्रीहिः द्विर्गताः आपः अस्मिन् इति बहुव्रीहिः ऋक्पूरब्धुः पथामानक्षे इति समासान्तः अ इति प्रत्ययः द्वि प्लस आप अथवा अप इति प्रातिपदिकम् अस्ति वा एवम् आम् आपः जलं द्विवारं गतः इत्यर्थः वा महोदय द्वीपम् इत्युक्ते द्विर्गताः आपः एवमेवं द्विर्गताः इत्युक्ते द्विवारं गतः इति न द्विधा गतः इति अर्थः द्विधा ओहो एवं एवम् अत्रैकप्रकारेण गतः अन्यत्रापि तथैव इदानीं द्विर्गतापः द्वीपम् इति यदस्ति तत् रूढौ अन्यदेव अस्ति इदानीं द्वीपं कस्य नाम इदानीं यस्य परितः जलं भवति तद् द्वीपं खलु आं सत्यं यस्य चतुर्षु दिक्षु जलं भवति तद् द्वीपम् इदानीं परन्तु विग्रहवाक्यम् अन्यदेव अस्ति रूढिः अन्यस्मिन्नेव अर्थे प्रयुक्तः इदानीं द्वीपम् इदानीं समीपम् इति वाक्यमेकं वर्तते समीपम् इति पदं वर्तते कः अर्थः अस्य सङ्गताः आपः अस्मिन् इति समीपम् समीपम् इत्यस्य इदानीं लौकिके प्रयोगे कस्मिन् अर्थे समीपशब्दस्य प्रयोगः भवति निकटम् इत्यस्मिन् अर्थे खलु निकटे अर्थे समीपशब्दस्य प्रयोगः परन्तु तत्र आपशब्दस्य अर्थः यद्यपि आपशब्दः यद्यपि वर्तते परन्तु तस्य अन्वर्थता नास्ति सङ्गता आपः अस्मिन् इति समीपम् इति तस्य विग्रहवाक्यं परन्तु तस्मिन् अर्थे यस्मिन् अर्थे अयं शब्दः समस्तपदो वर्तते समस्तपदं वर्तते तस्मिन्नेव अर्थे अद्यत्वे तस्य प्रयोगः नास्ति रूढिः अन्यथा जाता वर्तते एवमत्र द्विर्गता आपः अस्मिन् इति बहुव्रीहिः समासः ऋक्पूरब्धूपधामानक्षेति सूत्रात् अ इति प्रत्ययः द्वि प्लस अप इति अस्ति अत्र किं प्राप्तमासीत् इको यणचि खलु इको यणचि इति प्राप्ते द्व्यन्तरुपसर्गेभ्योपईत् इति एकं सूत्रं वर्तते द्वि अंतर उपसर्ग एतेभ्यः उत्तरस्य अपः किं भवति ईकारादेशो भवति एतेभ्यः उत्तरस्य अपः ईकारादेशो भवति इति उच्यते इदानीं द्विशब्दादुत्तरस्य अपशब्दस्य किं भवति ईकारादेशः ईकारादेशः कुत्र स्यात् अन्त्यस्य अलः स्यात् खलु अलोन्त्यस्य इति परिभाषया अपः इति षष्ठी द्व्यन्तरुपसर्गेभ्यः अपः इति षष्ठी विभक्तिर्वर्तते अत्र अलोन्त्यस्य इति सूत्रम् आगत्य अत्र अन्त्यस्य अकारस्य स्थाने स्यात् इति अन्त्यस्य ईकारादेशे प्राप्ते बाधित्वा
किं भवति आदेरेव भवति इकारादेशः जन्तर्पसर्गेभ्योप ईत् इति द्विशब्दादुत्तरस्य अपः ईत्वं विधीयते तच्च ईत्वम् अप आदेर्भवति न अन्त्यस्य इति द्वि प्लस् ईप् ईप इति किं भवति इदानीं द्वीपम् इति रूपम् अवगतं वा आं महोदय अन्तर्गताः आपः इति अन्तरीपम् एवं सङ्गता आपः अस्मिन् इति समीपम् एवं द्व्यन्तरूपसर्गेभ्योप ईत् आसीनो यजते इत्यादिषु किम् ईदासः इत्यादिषु अस्य सूत्रस्य उपयोगं पश्यामः अवगतं वा आम् अत्र इदं सूत्रं परिसमाप्तं भवति आदेशपरस्य इति सेकेंड एग्जांपल अंतर्गताः आपः अस्मिन् इति अन्तरीपम् अन्तर् तदनन्तरम् अप् तद् ईप इति भवति अन्तर् ईपम् अन्तरीपम् ओके ओके अन्तरीपम् सम प्लस अपः सम प्लस अपः समीपम् द्वि अन्तर् उपसर्ग द्वि इति प्रातिपदिकम् अन्तर् इति सम् इति उपसर्गः द्वि अन्तर् उपसर्ग एतेभ्यः उत्तरस्य अपः ईकारादेशो भवति न द्वि इत्यस्य उदाहरणम् अन्तर्शब्दस्यापि उदाहरणम् उपसर्गस्य उदाहरणं सम् ओके अन्तर्शब्दः उपसर्गः नास्ति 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 द्विशब्दोऽपि नास्ति आदेः परस्य इदानीम् अलोन्त्यस्य सूत्रस्य अपवादसूत्राणि आरब्धानि खलु आदेः परस्य इत्यतः इदानीम् एकं सूत्रं पुनः योजयति अनेकाल्षित् सर्वस्य अनेकाल्षित् सर्वस्य पदविभागः कथं भवति अनेकाल्षित् इति एकं पदं प्रथमा विभक्तिः एकवचनं तस्य सर्वस्य इति षष्ठी विभक्तिः एकवचनम् अनुवृत्तिः षष्ठी स्थाने योग इत्यस्य अनुवृत्तिः वर्तते अनेकाल्यः आदेशः षिच्च सः सर्वस्य षष्ठी निर्दिष्टस्य स्थाने भवति अनेकाल्यः आदेशः यः अनेकाल् अस्ति एवं षिदादेशश्च यः सः किं भवति सर्वस्य षष्ठी निर्दिष्टस्य भवति अन्त्यस्य न इत्यर्थः उदाहरणानि कानि अस्तेर्भूः इति अस्तेः भूः अस्तेः इत्यत्र षष्ठी विभक्तिः अस्ति वा षष्ठी निर्दिष्टस्य कः अर्थः स्थाने योगा इति अर्थः अस्तेः स्थाने भू इति आदेशः भवति कदा भवति अर्धधातुक प्रत्यये परे परे नास्ति विषये एव अर्धधातुके विवक्षितायाम् अर्धधातुक विवक्षितायाम् अर्धधातुकस्य विवक्षा यदा भवति तदा एव अस्धातोः भू इति आदेशः भवति तस्य उदाहरणानि भविता भवितुं भवितव्यम् इति आर्धधातुके इति विषयसप्तमी अतः तृज् विषये एव अस्तेः भू इति आदेशः भवति अत्र षष्ठी निर्दिष्टस्य अस्तेः इत्यस्य सर्वस्य स्थाने भू आदेशः भवति कुतः भू इति अनेकाल् अतः एवं वा भू इति अनेकाल् आदेशः अतः अस्तेः अन्त्यस्य स्थाने न भवति अपितु सर्वस्य स्थाने भवति अनेकाल् आदेशः यः सः सर्वस्य स्यात् इति एवं च अस इत्यस्य स्थाने भू इति आदेशः भवति संपूर्णस्य स्थाने भू इति आदेशः भवति
न तु अभू इति अस् इत्यस्य सम्पूर्णस्य स्थाने भू आदेशः अतः भू इत्येव रूपं तत् भूतृश्च भविता इति रूपम् इडागमः गुणः सर्वं एवम् अस् धातोः तुमुन् प्रत्यय विवक्षायां भू इति आदेशो भवति भू आदेशे जाते भूतुमुन् भवितुं भूतव्य भवितव्यं तुमुन् प्रत्ययः केन सूत्रेण भवति क्रियार्थायां क्रियायां किमपि तुमुनलं क्रियार्थायां समानकर्तृकयोः पूर्वकाले समानकर्तृकयोः पूर्वकाले यत्र क्रियाद्वयं वर्तते उभयोः अपि समानः कर्ता तत्र पूर्वकालक्रियायाः द्योतनार्थं तत्र तुमुन् प्रत्ययो भवति समानकर्तृकपूर्व कृत्वा त्वा प्रत्ययः क्षम्यतां तदैव अहं त्वा प्रत्ययः तथा भवति तुमुन् प्रत्ययः केन सूत्रेण भवति क्रियार्था क्रिया तुमुन्वलो क्रियायां क्रियार्थायां तुमुन्वलो क्रियायां क्रियार्थायां तुमुन्वलो क्रियायां तुमुन्वलो क्रियायां क्रियार्थायां क्रियार्थक्रियायां द्योत्यां तुमुन् इति प्रत्ययः भवति अत्र सर्वत्र अस् इति धातुः तस्य स्थाने भू इति आदेशः सम्पूर्णस्य स्थाने भवति अस्तेः भूः इति अवगतं वा इदानीं षिदादेशः अनेकाल्यः आदेशः षिच्च इत्युक्तं खलु षितः उदाहरणानि प्रदर्शयन्तु स्मर्यते चेत् जस् शसोः अत्र षितादेशः खलु इदम इष् षिदादेशः अस्ति वा इदम् इत्यस्य इ इति आदेशः भवति इदम इष् उदाहरणार्थं इह इति एकम् उदाहरणं पर्यते वा अष्टाध्यायी वर्तते वा कृपया पश्यन्तु पञ्चमाध्यायस्य तृतीयपादम् अवलोकयन्तु पञ्चमाध्यायस्य तृतीयपादम् एकवारम् अवलोकयन्तु आदौ एव वर्तते इदम इष् इति एकं सूत्रं वर्तते लब्धं वा इदम इष् लब्धं वा तत्र इदम् इत्यस्य इ इष् इति आदेशः भवति इदमः इष् आदेशो भवति कदा कदा भवति सर्वनामस्ति सर्वनाम कस्मिन् परतः भवति सप्तम्यन्तं पदम् अर्थते वा उपरि पश्यन्तु कृपया प्राग्दिषु विभक्तिः असंज्ञा यदा अस्ति तदा तथा नास्ति इदम इष् इति कुत्र अस्ति इदं सूत्रं किं संख्या का संख्या अस्य सूत्रस्य 5.3.3 3 एव वा ओ अस्तु अस्मिन् प्रकरणे ये प्रत्ययाः विधीयन्ते तत्र किं सर्वनाम बहुभ्यः अद्व्यादिभ्यः इति एकं सूत्रम् अस्ति वा एवं किं सर्वनाम बहुभ्यो अद्व्यादिभ्यः इति एकं सूत्रं वर्तते अत्र ये प्रत्ययाः विधीयन्ते एतेभ्यः विधीयन्ते किं सर्वनाम बहु इत्येतेभ्यः विधीयन्ते तत्र इदं शब्दात् विधीयते यदि अयं प्रत्ययः अथवा येषु प्रत्ययेषु परेषु इदम् इति शब्दस्य किं भवति इष् इति आदेशो भवति एवमस्ति इदानीम् इष् आदेशः किमस्ति षकारः अन्ते अस्ति
अस्ति वा एवं? आम् षकारस्य अनुबन्धलोपे जाते अनुबन्धः लोपः केन भवति? हलन्त्यम् इति सूत्रेण भवति। हलन्तम् हलन्त्यम् एव शिष्यते लशक्वतद्धिते इति न भवति। कुतः? अन्ते अस्ति अन्त्ये षकारः अन्त्ये अस्ति अन्ते अस्ति अन्ते अस्ति। अन्यच्च अयं प्रत्ययः नास्ति खलु? आम् आदेशः लशक्वतद्धिते कस्य अनुबन्धं करोति? कस्य इत्संज्ञां करोति इति चेत् प्रत्ययस्य प्रत्ययस्य आदौ विद्यमानानां लकार शकार वर्गाणाम् इत्संज्ञा भवति इति अर्थः तस्य खलु? अयम् इष् आदेशः सः प्रत्ययस्य नास्ति अपितु साक्षात् प्रातिपदिकस्य एव इष् इति आदेशः भवति। इदमः इष् इति। अत्र सर्वत्र किम् अस्ति? इकारः अवशिष्यते। इकारः एकल् अस्ति। सर्वस्य स्थाने इष्यते। इदं शब्दस्य सर्वस्य स्थाने इकारादेशः इष्यते। अतः अनेकाल् इति एतावत् यदि सूत्रं वर्तते तर्हि इशादेशः सर्वस्य स्थाने न स्यात्। अस्ति वा एवम्? अतः सर्वादेश सिद्ध्यर्थम् अत्र सर्वादेश साधयितुं सूत्रकारः किं करोति? अनेकाल् षित् सर्वस्य इति षित् इति ग्रहणं योजयति। शितः कल्वपि जश् शसोः शिः इति एकं सूत्रं। किं करोति इदं सूत्रं? शि आदेशं शास्ति। कस्य? जस् अन्यत् शस् इत्यनयोः। प्रथमा विभक्तिः बहुवचनं जस्, द्वितीया विभक्तेः बहुवचनं शस्। अनयोः स्थाने शि इति आदेशः भवति। कदा भवति? नपुंसकात् उत्तरस्य। एवं वा? नपुंसकात् उत्तरस्य जस् शसोः शिः। कुण्डानि तिष्ठन्ति, कुण्डानि पश्य। जसः उदाहरणं कुण्डानि तिष्ठन्ति, शसः उदाहरणं कुण्डानि पश्य इति। अत्र किं जायते? कुण्ड जस् शि इति आदेशः भवति। जस् शसोः शिः इति। इदानीम् एकः प्रश्नः आयाति। अयं शिः आदेशकाले अनेकाल् अस्ति वा न वा? आम् अस्ति। अस्ति खलु? इदानीं शिः इति आदेशः। शि आदेशस्य शकारस्य इत्संज्ञा केन सूत्रेण स्यात्? लशक्वतद्धिते। तदर्थम् एकः अंशः इदानीं ज्ञापितः। कः अंशः अपेक्षितः लशक्वतद्धिते इत्यस्य कृते? प्रत्ययः खलु? प्रत्ययस्य आदौ विद्यमानस्य लकार शकार कवर्गाणाम् इत्संज्ञा भवति इत्युक्तं लशक्वतद्धिते। शि आदेशः आदेश अवस्थायां प्रत्ययसंज्ञः अस्ति वा? संज्ञकः अस्ति वा? न। आदेशे कृते आदेशे जाते खलु अयं प्रत्ययसंज्ञकः शि। तदनन्तरम् एव खलु इत्संज्ञा। इत्संज्ञायां सत्यां खलु एकाल्। आदेशकाले अनेकाले एव तर्हि अनेकालत्वेनापि सर्वादेशः सिद्ध्यति। किमर्थं षित्करणं करोति इति प्रश्नः। अवगतं वा? आदेश अवस्थायामेव इत्संज्ञा न भवति। आदेशः स्यात् आदेशे जाते प्रत्ययः इति स्थानिवद्भावेन प्रत्ययत्वं प्रत्ययत्वे सति तदनन्तरम् इत्संज्ञा भवति। एवं च आदेशस्य अनन्तरम् इत्संज्ञा भवति। आदेशे कृते एकाल् भवति। आदेश अवस्थायां तावत् अनेकालेव अस्ति। अनेकाल्त्वादेव सर्वादेशः सिद्ध्यतु। किमर्थमिदं करणं करोति? अनेकाल् षित् सर्वस्य इत्यर्थः। किमर्थं षित् इति योजयति भवान् इति सूत्रकारस्य उपरि शङ्का। अवगतं वा? अरे यदि इदं प्रयोजनं नास्ति तर्हि तद्दृष्टं खलु अस्माभिः इदम इष् इति। इदम इष् इति दृष्टं खलु अस्माभिः। तदुदाहरणं भवितुमर्हति। इह इति उदाहरणं तत्र इदं शब्दस्य अनन्तरं ह इति प्रत्ययः भवति।
तत्र इह इति रूपम् इदं शब्दस्य इकारादेशः भवति इष् इदम इष् इति तदर्थमिदं सूत्रम् अपेक्षितं खलु यतः अत्र उपदेशावस्थायामेव इत्संज्ञा भवति हलन्त्यम् इति सूत्रेण अत्र लशक्वतद्धिते इति सूत्रं न गच्छति खलु इदम इष् तदर्थमिदम् अपेक्षितं कुण्डानि तिष्ठन्ति कुण्डानि पश्यति उदाहरणं नास्ति अस्य षित् उदाहरणं किं षित् इत्यस्य उदाहरणम् इह इति रूपम् इह इति उदाहरणं स्यात् खलु इति चेत् तत्रापि उच्यते अत्रापि शङ्का इयं वर्तते का इयं शङ्का आदेशः कस्य इदमः इति उच्यते इदमः इष् इति आदेशः भवति इदानीम् आदेशे कृते हलन्त्यमित्यस्य सञ्चारः करणीयो वा अथवा आदेशात् पूर्वमेव कर्तव्यो वा अनन्तरं कुर्मः सर्वत्र यत्र यत्र शकारेण सह भवति आदेशः तत्र सर्वत्र अनेकाल्तम् आश्रित्य आदेशं कुर्मः आदेशे जाते शकारं शकारस्य अपसरणं कर्तुं शक्यते इति कृत्वा सर्वत्र अनेकाल्त्वादेव सर्वादेशः सिद्ध्यति मा कुरुषित्करणम् इति तत्र सूत्रकारस्य उपरि शङ्का आक्षेपः अवगतं वा इदम इष् इत्यत्र अपि हलन्त्यम् इत्यस्य सूत्रस्य सञ्चारात् पूर्वमपि अथवा पूर्वमेव आदेशः क्रियताम् कृते आदेशशकारं लोपयतां लोपे जाते इष्टं सिद्धं तु अस्त्येव यतः शकारः अस्ति शकारेण सह अनेकाल्त्वात् सर्वादेशः सर्वादेशे कृते हलन्त्यम् इति लोपयतु इति चेत् अत्र उच्यते इदं षित्करणं किमर्थं कृतं सर्वत्र एवं कर्तुं शक्यते एवं शक्यते तर्हि षित्करणं निष्प्रयोजकं भवति खलु किमपि प्रयोजनं नास्ति षित्करणस्य प्रयोजनं किमपि एवं सिद्धे पुनः षित्करणं किमर्थं करोति सूत्रकारः अनेकाल्त्वादेव सर्वत्र सर्वादेशे सिद्धे पुनः षित्करणं किमर्थम् इति चेत् एतदर्थं किं तत् षिद्ग्रहणं ज्ञापनार्थं नानुबन्धकृतम् अनेकाल्त्वम् इति अनुबन्धं नाम संज्ञा अनुबन्धो नाम अनुबन्धकृतम् अनेकाल्त्वं न इत्यर्थः पुनः एकवारं वदतु महोदय अनुबन्धकृतम् अनेकाल्त्वं नाम इष् इति आदेशः षि इति आदेशः अनेकाल् केन शकारेण सह खलु अनेकाल् इति व्यपदेशः षि इत्यस्य कदा भवति यदा अनुबन्धेन सह भवति अनुबन्धेन शकारेण सह इकारः अनेकाल् एवं वा अनुबन्धकशकारेण सह इकारः इदम इष् इत्यत्र इष् अनेकाल् अस्ति वा अयम् आदेशः अनेकाल् अस्ति केन अनेकाल् व्यपदेशम् अर्हति केन अनुबन्धेन सह यदि अनुबन्धः नास्ति तर्हि एकाल् एवं च एकाल्त्वम् अनेकाल्त्वं कदा परीक्षणीयम् इति चेत् अनुबन्धकृतं न स्यात् अनुबन्धकृतम् अनेकाल्त्वं यदि अस्ति अनुबन्धेन विना अनुबन्धं विना यदि एकाल् तर्हि तस्य मुख्यव्यपदेशः कः इति चेत् एकाल् व्यपदेशः एव मुख्यः अनेकाल् व्यपदेशः न करणीयः तत्र अवगतं वा अनुबन्धकृतम् अनेकाल्त्वं न अनुबन्धकृतम् अनेकाल्त्वं न इत्यर्थः अनुबंध को निकालने के बाद ही हम एकाल या अनेकाल हम देखना चाहिए एकाल है या अनेकाल है इदं कदा परीक्षणीयम् इति चेत् अनुबन्धं सर्वम् अपसृत्य परीक्षणीयम् अनुबन्धलोपे कृते इत्संज्ञायां सत्यां तस्य लोपे च जाते यदवशिष्यते तदनन्तरं परीक्षणीयं किम् इदानीम् एकाल् वा अनेकाल् वा आदेशः अत्र षित् इति एकाल् भवति एतदनुक्रमेण षित् इति आगमः आदेशः क्षम्यताम् षि इति आदेशः एकाल् भवति
अत्र तावत् जस्यसोः शिः इत्यत्र तावत् अनेकाल्त्वादेव सर्वादेशः, अत्र शित्वात् सर्वादेशः नास्ति। अत्र हा, अत्र यतः शकारस्य अनुबन्धः कदा भवति? शकारस्य इत्संज्ञा कदा भवति? आदेशोत्तरमेव भवति। आदेश अवस्थायाम् अनुबन्धकार्याणि न भवन्ति। आदेशविधौ शकारस्य इत्संज्ञा न भवति। अत्र तावत् कुण्डानि इत्यत्र जसः स्थाने यः शी आदेशः भवति सः अनेकाल्त्वादेव भवति। इदम इष् इत्यादिषु यत्र हलन्त्यम् इत्यनेन शकारस्य इत्संज्ञा, एवमेव अग्रेपि तद् एकं सूत्रं वर्तते, लिटस्तझयोः एशिरेच् इति सूत्रं दृष्टं वा? पर्यते वा? लिटस्तझयोः एशिरेच् इति कुत्र अस्ति इदं सूत्रं? तृतीयाध्यायस्य चतुर्थपादस्य सूत्रमिदम् अन्ते वर्तते। लस्य इत्यस्य अनन्तरं वर्तते तत् पश्यन्तु। लिटस्तझयोरेशिरेच्। तत्र एष् इति शकारेण सह एकारादेशः अस्ति। एवं वा? लिटः तकारस्य एष् इति आदेशः, लिटः त। एवं झ इत्यस्य इरेच्, इरेच् इति अनेकारादेशः, तत्र तु नास्ति। तत्र एष् इत्यत्र शकारः वर्तते, एकारश्च वर्तते, अनुबन्धेन सह अनेकाल् अस्ति वा? एवम् एष् अनुबन्धेन सह अनेकाल्, अनुबन्धं विना एकाल्। अनुबन्धकृतम् अनेकाल्त्वम् अनेकाल्त्वं न इति परिभाषा। अनुबन्धं विना एकाल्त्वम् अनेकाल्त्वं न परीक्षणीयम्। अनुबन्धं विना एकालस्ति वा अनेकालस्ति वा इति परीक्षणीयं। तेन किं भवति? अनुबन्धे अपसृते, अनुबन्धकार्ये कृते किं भवति? एकालेव अवशिष्यते। अत्र शङ्का का अस्ति इति चेत् आदेशावस्थायाम् अनुबन्धेन सह सर्वे आदेशाः अनेकाल् भवन्ति। यत्र यत्र षित् वर्तते तत्र सर्वत्र अनुबन्धकृतम् अनेकाल्त्वं वर्तते एव सर्वत्र। अनुबन्धेन सह आदेशं कुर्मः, तदनन्तरं शकारस्य अपसरणं कुर्मः, अनेकाल् सर्वस्य इति सूत्रं पर्याप्तम् इति कश्चित् पृच्छति। तस्य समाधानम् एवं वर्तते, अनुबन्धकृतम् अनेकाल्त्वम् अनेकाल्त्वं न, एवं सूत्रकारस्य अभिप्रायः। अतः किं भवति? अनुबन्धस्य अपसरणं कृत्वा यदि एकाल् अवशिष्यते तर्हि एकाल्। अवगतं वा? अनुबन्धे अपसृते यदि अनेकाल तदेव अनेकाल। इस उदाहरण में येष त के जगह में येष करने के लिए, उस अनुबंध करने के लिए हमको पहले ये स्थानीयवत् भाव से प्रत्ययत्व होने के बाद ही अनुबंध कर सकते हैं। जरूरी नहीं है, क्योंकि यतः तत्र एष् इति योऽयम् आदेशः भवति, तस्य शकारस्य इत्संज्ञा केन सूत्रेण भवति? हलन्त्यम् इति सूत्रेण भवति। हलन्त्यम् इति सूत्रस्य कृते प्रत्ययं संज्ञायाः अपेक्षा नास्ति। एवं वा? प्रत्ययस्य अपेक्षा नास्ति। अतः तत्र आदेश अवस्थायामेव शकारस्य लोपः भवति।
ओ एतत्तु यदि अनुबन्धं कुर्मः चेत् एतत् एकाल् भवति अलोन्त्यस्य इति सूत्रात् अन्त्ये भवति अतः षित् सर्वादेशः भवतु इति आशय। अयमाशयः। अनुबन्धे लोपे जाते किं भवति अलोन्त्यसूत्रस्य विषयः भवति। अलोन्त्यस्य इत्यस्य विषयः भवति यत्र यत्र षकारम् आयोजयति सूत्रकारः। यत्र यत्र षकारस्य आसन्दनं करोति अनुबन्धरूपेण तत्र सर्वत्र अनुबन्धलोपे जाते एकाल् भवति आदेशः। एकाल्त्वात् अलोन्त्यस्य इति सूत्रस्य विषयः अयं भवति षिदादेशः। अयं वृत्तिकारेण योऽयं यदिदम् उदाहरणं प्रदर्शितं कुण्डानि तिष्ठन्ति कुण्डानि पश्य इति एतत् साधु उदाहरणं नास्ति वस्तुतः। अत्र तावत् शी इत्यस्य सर्वादेशः भवति तदनन्तरमेव षकारस्य इत्संज्ञा भवति। वस्तुतः अस्य शुद्धम् उदाहरणं किम् एधे सारी क्षम्यताम् एधे इति पस्पर्धे एष् पस्पर्धे इति लिट्लकारे पस्पर्धे इति तद् एकम् उदाहरणम्। इह इदानीम् इत्यादीनि उदाहरणानि स्यात्। अवगतं वा? इदं तावत् दृष्टम् एवमेव उपन्यस्तं बहु चिन्तितं नास्ति इति मन्ये वृत्तिकारेण। कुण्डानि तिष्ठन्ति कुण्डानि पश्य इति साधु उदाहरणानि नास्ति। अनेनैव सूत्रेण अत्र शी सर्वादेशः भवति इति नियमः नास्ति। अत्र तु अन्यकालत्वादेव सर्वादेशः। अवगतं वा? चित्ग्रहणं ज्ञापनार्थं नानुबन्धकृतम् अनेकाल्पम्। इदं तु ज्ञापनम् अस्ति। इदं ज्ञापनं सूत्रकारस्य वर्तते। अतः सूत्रकारः किं करोति अनेकाल् षित् सर्वस्य इति षिद्ग्रहणं करोति। अवगतं वा? आं महोदय। एवं च अनुबन्धलोपे कृते यदि एकाल् वर्तते तर्हि अलोन्त्यस्य एव भवति तत्र। अत्र यदि षित् अस्ति तर्हि तत् सर्वस्य भवति। यदि षित् नास्ति आदेश अवस्थायाम् अनुबन्धेन सह अनेकाल् वर्तते तर्हि अनेकाल् अस्ति इति कृत्वा सर्वादेशः नैव कार्यः। आदेश अवस्थायाम् अनुबन्धेन सह यदि आदेशः अनेकाल् अस्ति तर्हि अनेकाल् आदेशः इति कृत्वा अनेकाल् षित् सर्वस्य इति सूत्रस्य सञ्चारः नैव कार्यः। किं कर्तव्यम् अनुबन्धलोपादिकं सर्वं कृत्वा अनुबन्धकार्यं कृत्वा परिशीलनीयं किम् इदम् एकाल् अस्ति वा अनेकाल् अस्ति वा इति। अनुबन्धलोपे कृते यदि अनेकाल् वर्तते तर्हि सर्वादेशः। अनुबन्धलोपे कृते यदि एकाल् तर्हि अलोन्त्यस्य। जो लास्ट वन अनुबंध लोप करने के बाद अगर वो अनेकाल बच जाए, अनुबंध के लोप होने के बाद भी वो अनेकाल बचे तो उसको सर्वादेश कीजिएगा। अनुबंध लोप के करने पर अगर वो एकाल हो जाए, आदेश अवस्था में अनुबंधों के साथ वो अनेकाल दिख रहा था, परंतु अनुबंधों को हटा देंगे, इत्संज्ञा से भी, इत्संज्ञा के जितने भी लायक वर्ण हैं उन सबको निकाल देंगे, तो जो बचेगा अगर वो एकाल हो जाए, अगर वो आदेश अवस्था में वो अनुबंध में शकार नहीं है, तो उसे क्या करना है? अलोन्त्यस्य सूत्र से अंत के स्थान में ही बिठाना है। अगर वो षित है तो सर्वादेश करना। षित नहीं है और अनुबंध के हटने पर वो एकाल हो जाए तो वो अलोन्त्यस्य सूत्र का ही विषय है। अवगतं वा? तत्र कुण्ड इ कुण्डानि अन्यत् सर्वं नुमागमः दीर्घः सर्वं स्मर्यते इति मन्ये। कुण्डानि अनेकाल्षित् सर्वस्य, अत्र सूत्रमिदं परिसमाप्तं भवति। अत्र एकं चिन्तितं मया,
सूत्रकारः वर्तते खलु। सूत्रकारः महर्षिचिन्तितम् इति एकं योजनीयम् इति। सूत्रस्य रचनां पश्यन्तु। एतावत्पर्यन्तं बहुदीर्घं प्रकरणं नागतम्, एतादृशं प्रकरणं नागतं खलु। तत्र सर्वादिप्रकरणमेकं विहाय, सर्वादीनि सर्वनामानि, सर्वनामप्रकरणमेकं विहाय एतावत् दीर्घं सम्यक् चिन्तितं सुचिन्तितं प्रकरणं नागतम्। अतः मया एवं चिन्तितं, महर्षि चिन्तितं कथम्, यः शास्त्रे स्थान्यादेशव्यवस्था कल्पनीया इति महर्षिणा चिन्तितं वर्तते। सः किं करोति, तत् साधयितुं, स्थान्यादेशव्यवस्थां साधयितुं किं करोति, षष्ठीस्थाने योग इति सूत्रं करोति। तदारम्भे किं चिन्तितं सूत्रकारेण, यत्र यत्र षष्ठी अनिर्धारितसम्बन्धविशेषः भवति तत्र स्थान्यादेशभावसम्बन्धः तस्याः षष्ठ्याः परिकल्पनीयः इति कृत्वा किं करोति सूत्रकारः, षष्ठीस्थाने योग इति सूत्रं रचयति। आदेशः यत्र यत्र षष्ठी विभक्तिर्भवति तस्याः यदि अर्थः अथवा सम्बन्धः निर्धारितः न भवति तदा एव तत्र स्थाने इत्यर्थः तस्य परिकल्पनीया इति सूत्रकारः चिन्तयति। तथा कृते किं भवति, अतिव्याप्तिर्भवति बहुत्र। एवं खलु। अकारस्य उदाहरणार्थं ची इति धातोः गुणो भवति इत्युक्तम्। गुणो भवति इत्युक्ते ची इत्यस्य गुणो भवति, इगन्तस्य अङ्गस्य गुणो भवति इत्युक्ते तत्र गुणसंज्ञकाः अकार एकार ओकाराः बहवः धावन्ति, अहं भवामि इति कृत्वा। अतः सूत्रकारेण पुनः किं चिन्तितं, स्थान्यादेशः भवति परन्तु सदृशतमः आदेशो भवति, सर्वे न उपतिष्ठन्ते इति। अतः किं करोति, स्थाने प्राप्यमाणानां मध्ये सदृशतमः एव आदेशः स्यात्, अन्ये न स्यात् इत्युक्ते अन्येषां स्थान्यादेशभावः नास्ति इति। असदृशतमानां येषां सादृश्यं नास्ति ते स्थान्यादेशभावं न लभन्ते इत्यर्थः। एवं वा, ये सदृशतमाः भवन्ति ते स्थान्यादेशभावं लभन्ते, ये असदृशतमाः सदृशतमाः न सन्ति ते स्थान्यादेशभावं न लभन्ते इत्यर्थः। अतः किं करोति सूत्रकारः, स्थानेन्तरतमः इत्युक्ते षष्ठीस्थाने योग इत्यस्य अतिव्याप्तिं वारयति। एवं वा, स्थानेन्तरतमः इति सूत्रेण। एवं वा। इदानीं तेन किं दृष्टं, ऋकारः एकः वर्तते, सः अत्यन्तं नाम अयोग्यः स्थाने वर्तते, यस्य स्थाने आदेशाः योग्याः न भवन्ति, सदृशतमाः। अतः किं करोति, स्थानेन्तरतमः उरण्णरपरः इति एकं सूत्रं करोति। केवलं ऋकारस्य स्थाने, ऋवर्णस्य स्थाने अण्णरपरो वक्तव्यः, येन सदृशतमः आदेशः तस्य स्यात् इति कृत्वा। इत्युक्ते स्थानेन्तरतमः इति सूत्रेण किं जातम्, अव्याप्तिः जाता उरण्णरपरः इत्यत्र खलु। क्षम्यतां, षष्ठीस्थाने योग इत्यस्य अधिव्याप्तिं वारयितुं स्थानेन्तरतमः इति सूत्रं कृतम्। अनेन सूत्रेण अस्य नियमेन षष्ठीस्थाने योग इत्यस्य अव्याप्तिः जाता उरण्णरपरः ऋवर्णस्य स्थाने। अत्र स्थान्यादेशभावः न जायते एव कस्यापि। अतः सूत्रकारः किं करोति, उरण्णरपरः इति योजयति। अवगतं वा, सूत्रकारः कथं चिन्तयति इति। तदनन्तरम उरण्णरपरः के बारे में क्या सोचा है वो नहीं समझा। हाँ, उरण्णरपरः के बारे में ये सोचा। अब षष्ठी स्थानीय योगा जो है वो सर्वत्र, जहां जहां भी षष्ठी होगी वहां पर स्थानीय और आदेश ये अर्थ करने चाहिए, और जो षष्ठी का कोई अर्थ संबंध विशेष का निर्धार ना हो वहां पर स्थानीय और आदेश ये भाव को कल्पना करनी चाहिए। इस संबंध का कल्पना जो है वहां पर करनी चाहिए। तो ये देखा कि सभी आदेश होने लगेंगे, गुण होगा तो कहने लगेंगे। इकार जो है, अकार एकार ओकार सभी के स्थानीय और आदेश ये होने लग जाएगा। तो सूत्रकार ने सोचा कि स्थानेन्तरतमः सूत्र कर देंगे, ताकि ये जो अतिव्याप्ति हो रही है स्थानीय षष्ठी स्थानीय योगा की,
उस पर रोक लगाया जाए। तो कहा जो सदृशतम है वो स्थानीय और आदेश भाव को प्राप्त करेंगे, जो सदृशतम नहीं है उनका स्थानीय और आदेश भाव नहीं। तो असदृश असदृश जो जितने भी आदेश थे उनको स्थानीय और आदेश भाव से ही निकाल दिया। जो अत्यंत सदृशतम है सिर्फ उन्हीं को षष्ठी स्थानीय योगा के साथ जोड़ा। यानी स्थानीय और आदेश ये दो ही होंगे, सदृशतम स्थानीय, सदृशतम आदेश। हाँ, अब उरण्रपरः सूत्र की रचना इसलिए करनी पड़ी क्योंकि स्थानांतरतमः जो है असदृशों को निकाल दिया उन्होंने स्थानीय और आदेश भाव से। अब ऋकार को बहुत जगहों पे षष्ठी के साथ जोड़ा गया है, पर उनके स्थान में जो आदेश होते हैं वो ऋकार के सदृशतम होते नहीं है, है ना। उदाहरणार्थम ऋकारस्य स्थाने गुणः प्राप्नोति इति मन्यते है, कर्ता। कर्ता अब गुण तो होगा, अकार एकार ओकार। स्थानी जो है वो ऋ, तो सदृशतम नहीं है, न स्थानीय सदृशतम है, न आदेश सदृशतम है, तो षष्ठी स्थानीय योगा ही नहीं आएगा यहाँ पर, है ना। तो ये जो नियम है स्थानांतरतमः का, उस नियम इतना उस पर अंकुश लगा दिया षष्ठी स्थानीय योगा का कि आप अगर सदृशतम स्थानीय है, सदृशतम आदेश है, तो ही आप स्थान्यादेश भाव को लाभ करेंगे। स्थान्यादेश भावं ते लभन्ते ये अत्यन्तं सदृशतमाः भवन्ति परस्परम्। इदानीं ऋकारस्य स्थानित्वमपि नष्टं भवति, यतः सदृशतमाः आदेशाः तस्य नास्ति इति कृत्वा, न सन्ति इति कृत्वा। एवं वा? अतः सूत्रकारः किं करोति, उरण्रपरः इति योजयति। इदानीं तत् पश्यन्तु, षष्ठी स्थाने योगा इत्यस्य अनन्तरम् उरण्रपरः इति नास्ति, स्थानेन्तरतमः इत्यस्य अनन्तरम् उरण्रपरः। तस्य कारणम् अवगतं वा? एवमेव किमर्थमस्ति इति। षष्ठी स्थाने योगा से अतिव्याप्ति का बचाव करने के लिए स्थानांतरतम आया, स्थानांतरतम से अव्याप्ति हो रही थी उसके लिए उरण्रपर आया, उसके कारण षष्ठी स्थानीय योगा की अव्याप्ति हो रही थी, अव्याप्ति हो रही थी। हाँ, राइट। स्थानांतरतमः की अव्याप्ति नहीं है। हाँ, स्थानांतरतमः उरण्रपर के होने के बाद भी आएगा। स्थानांतरतमः के रहते षष्ठी स्थानीय योगा की अव्याप्ति होती थी उरण्रपर से, तो उरण्रपर से उसको निकाला। अवगतं वा? सूत्रकारस्य सूत्र करणे अयं क्रमः किमर्थम् इति। सामान्यं सूत्रम् एकं रचयति, तदनन्तरं तस्य अतिव्याप्ति अव्याप्ति दोषान् दृष्ट्वा अन्यानि योजयति सः। उरण्रपरः इत्यस्य अनन्तरं किं कृतवान्, सः चिन्तितवान् षष्ठी स्थाने योगा इति कृतं, स्थानांतरतमः इत्यपि कृतं, परन्तु षष्ठी स्थाने योगा इत्यस्य कश्चन अंशः अवशिष्टः वर्तते। स्थानीय आदेशभावः लभते, परन्तु षष्ठी निर्दिष्टस्य सम्पूर्णस्य भवति वा आदेशः इति चिन्तितं सूत्रकारेण। किं चिन्तयति, यदि एकवर्णात्मकः आदेशः भवति तर्हि षष्ठी निर्दिष्टस्य सम्पूर्णस्य मा भूत्, अन्त्यस्य एव भवेत्। षष्ठी निर्दिष्टस्य अन्त्यस्य स्यात् इति कृत्वा किं करोति, अलोन्त्यस्य इति सूत्रं करोति। इत्युक्ते षष्ठी स्थाने योगा इत्यस्य अतिव्याप्तिं वारयति स्थानांतरतमः। स्थानांतरतमः इति नियमात् षष्ठी स्थाने योगा इत्यस्य या अव्याप्तिः जाता तस्य वारणम् उरण्रपरः इति। इदानीम् अस्यैव शेषभूतं वाक्यम् अलोन्त्यस्य इति। अवगतं वा? एकवर्णात्मकः यः आदेशः सः सर्वस्य स्थाने न भवति। स्थान्यादेशभावः कुत्र कल्पनीयः इति चेत् अन्त्यवर्णस्य कल्पनीयः इति अर्थः। षष्ठी निर्दिष्टस्य अन्त्यस्य अलः स्थानी इति व्यपदेशः,
तस्य स्थाने आदेशः, यदि आदेशः एकवर्णात्मकः भवति चेत्। आदिश्यमानः यदि एकवर्णात्मकः तर्हि षष्ठीनिर्दिष्टस्य अन्त्यस्यालः एव तत्र स्थानित्वेन विपदेशः। स्थानी तो सिर्फ अंत्य अल होगा, संपूर्ण स्थानी नहीं होगा, वो पूरा समुदाय स्थानी नहीं होगा। अवगतं वा? अग्रे अनेकालादेशाः सर्वस्य भवति इति वक्ष्यामि। इसका मतलब क्या हुआ? जब ये सूत्रकार कर रहे थे तभी सूत्रकार ने ये सोचा था कि अगर एकाल रूप आदेश होगा, इसका मतलब अनेकाल भी आदेश होंगे, है ना? अगर एकाल आदेश हो रहे हैं तो वो अंत्यस्य भवति। तस्य तात्पर्यं किम्? अनेकाल आदेशाः अपि सन्ति इति। अनेकाल आदेशः सर्वस्य भवतु, एकाल आदेशः अन्त्यस्य भवतु इति। अलोन्त्यस्य सूत्रस्य संरचनवेलायां सूत्रकारेण किं चिन्तितम्? एकवर्णात्मकः आदेशः षष्ठीनिर्दिष्टस्य भवति इत्युक्ते अनेकालादेशः सर्वस्य स्थाने भवन्ति इति अग्रे वक्ष्यति सः। अग्रे अनेकालादेशः सर्वस्य भवति इति वक्ष्यामि। तत्र ङिदादेशाः अन्त्यस्य इष्यन्ते। ये अनेकाल सन्ति परं अन्त्यस्य इष्यन्ते। अतः किं करोति? ङिच्च इति सूत्रं करोति। ङिदादेशः अन्त्यस्य एव भवतु। यद्यपि ङिदादेशाः बहवः अनेकाल ते सर्वस्य स्थाने प्राप्नुवन्ति, तद् मा भूत् इत्येवमर्थम् अलोन्त्यस्य इति सूत्रस्य अनन्तरम् इदं सूत्रं योजयति। ङिच्च इति अन्त्यस्य एव भवतु इति, अन्त्यस्य इत्येव। अवगतं वा? अवगतम्। तदनन्तरं किं चिन्तितम्? अलोन्त्यस्य इत्यस्य अतिव्याप्तिः दृष्टा अनेन। अलोन्त्यस्य इत्यस्य अव्याप्तिं ङिच्च इति वारयति। तदनन्तरम् अतिव्याप्तिं दृष्टम्। अतिव्याप्तिं दृष्ट्वा सूत्रकारः किं करोति? तस्मादित्युत्तरस्य इति सूत्रं दृष्ट्वा ओहो तस्मिन् इति निर्दिष्टे पूर्वस्य तस्मादित्युत्तरस्य इत्यादि सूत्राणि उक्तानि सन्ति। तत्र तस्मादिति सूत्रात् या षष्ठी प्रकृता भवति तत्रापि अलोन्त्यस्य इति परिभाषा यदि गच्छति तर्हि दोषः स्यात् खलु? तस्मादित्युत्तरस्य इति उत्तरस्य इति करोति। उत्तरस्य इत्यत्र षष्ठी विभक्ति। पंचमी निर्देशात् विधिमार्गम् अव्यवहितस्य परस्य भवति इति। तत्र परस्य इति षष्ठी भवति, तत्र अलोन्त्य परिभाषा पुनः गच्छति। एकालादेशः चेत् तर्हि अन्त्यस्य स्यात् इति। इत्युक्ते अलोन्त्य परिभाषायाः अतिव्याप्तिं दृष्ट्वा आदेः परस्य इति करोति। अलोन्त्यस्य इति न प्रवर्त्यताम् इति कृत्वा आदेः परस्य इति करोति। अवगतं वा? अलोन्त्य परिभाषायाः अतिव्याप्तिवारणार्थम् आदेः परस्य, अलोन्त्य परिभाषायाः अव्याप्तिं वारयितुं ङिच्च इति। एवमस्ति वा? आदेः परस्य। आदेः परस्य इत्यस्य अनन्तरं किं करोति? अनेकालादेशाः शितश्च सर्वस्य स्थाने स्युः इति करोति। सामान्यं सूत्रं पुनः अन्ते स्थापयति। अनेकाल्शित् सर्वस्य। अवगतं वा? अत्र अनेकाल सर्वस्य षिच्च इति द्विवारं न करोति। यथा तत्र अलोन्त्यस्य इत्यत्र ङित् इति शब्दं न योजयति सः। कुतः? तो हि ङिच्च इति अनेन यतः अलः इति षष्ठी, अन्त्यस्य इति षष्ठी, तत्र ङित् इति योजयितुं न शक्यते सत्यं खलु? भिन्नविभक्त्यन्तं ङित् इति। अत्र तु समानविभक्तिः, समानाविभक्तिः अनेकाल षित् इति।
अनेकाल शिच्च किं भवति सर्वस्य स्थाने भवति इति एकं सूत्रं करोति। अत्र सम्भवः अस्ति अतः एकं सूत्रं करोति। अलोन्त्यस्य इत्यत्र सम्भवः नास्ति अतः सूत्रद्वयं करोति। अलोन्त्यस्य अन्यत् ङिच्च इति सूत्रद्वयं करोति। अवगतं वा? आं महोदय। यदि तत्र एकं सूत्रं स्यात् ङित् अलोन्त्यस्य इति, तत्र कः अर्थः स्यात्? ङिदादेशाः एव अलोन्त्यस्य स्यात् इति अर्थः स्यात्। अतः सदोषः मा भूत् इति कृत्वा किं करोति सूत्रकारः? अलोन्त्यस्य इति एकं सूत्रं करोति, तदनन्तरं ङिच्च इति करोति। यदि एकं सूत्रं स्यात् तत्र ङिदलोन्त्यस्य इति स्यात्, तदा कः अर्थः स्यात्? ये ङिदादेशाः भवन्ति ते अलोन्त्यस्य अन्त्यस्य लः भवन्ति। अन्ये ये एकालादेशाः सन्ति ते षष्ठे निर्दिष्टस्य सम्पूर्णस्य स्थाने इति कथ्यते। एवं वा? अवगतं वा? सूत्रकारः सूत्रं कथं रचयति, तत्र एकं सूत्रं किमर्थं न करोति? यत्र अवकाशः अस्ति तर्हि एकं सूत्रमेव करोति। अतिव्याप्ति अव्याप्तिं सर्वं दृष्ट्वा सूत्रन्यासं करोति। अवगतं वा? अस्य प्रकरणस्य अनन्तरं This is not clear. Alontasya and ङिच्च, why it is not one sutra? सूत्रद्वयं कृतं खलु? अलोन्त्यस्य ङिच्च इति सूत्रद्वयं कृतम्। एकं सूत्रम् अत्र यथा करोति अनेकाल षित् सर्वस्य इत्यत्र अनेकाल सर्वस्य षिच्च इति न कृत्वा एकं सूत्रं करोति खलु तत्र? सत्यं सत्यं। तथा अलोन्त्यस्य इत्यत्रैव ङिच्च इति किमर्थं न योजयति? एकं सूत्रं कर्तुं शक्यते खलु? एकः एव अर्थः अभीप्सितः। एकालादेशः ङिदादेशः च अन्त्यस्य स्यात् इति एकं सूत्रं किमर्थं न करोति इति शङ्का भवति। तर्हि एकं सूत्रम् यदि कुर्मः तर्हि सूत्रं कथं स्यात्? ङिदलोन्त्यस्य इति स्यात्। ङिदलोन्त्यस्य इति स्यात्। ङिच्च इत्यत्र चकारः अलोन्त्यस्य इति अन्त्यस्य इति पदस्य अनुवृत्तिद्योतनार्थं चकारः। ङिच्च में जो चकार है वो ऊपर वाले जो सूत्र है अन्त्यस्य, इसकी अनुवृत्ति को दर्शाने के लिए। अगर एक ही सूत्र करेंगे तो चकार की आवश्यकता नहीं है। तो ङिदलोन्त्यस्य ये सूत्र होगा। ङिदलोन्त्यस्य सूत्रार्थ क्या होगा? अब ङित जो आदेश है वो अंत्य के अल के स्थान में होगा। ये इष्ट है क्या? इष्ट तो है, पर ये अव्याप्त हो जाएगा, अव्याप्ति होने लगेगी, क्योंकि सूत्रार्थ ये होगा कि जो ङिद आदेश है वो अंत्य के स्थान में होंगे। तो दूसरे आदेश जो एकाल है वो क्या होंगे? उसके बारे में तो ये सूत्र बताएगा नहीं कोई। अगर ङित शब्द को अलोन्त्य सूत्र में ही जोड़कर एक सूत्र बनाएंगे ङिदलोन्त्यस्य ऐसे, तो क्या होगा सूत्रार्थ? ङित जो आदेश है वह अन्त्यस्य अलह स्थाने भवति। ङित जो आदेश है वो अंत के अल के स्थान में होगा। जो एकाल आदेश हैं जो दूसरे हैं वो किसके स्थान में होंगे फिर? इसके बारे में सूत्र कुछ नहीं बताएगा, है ना? हाँ, तो इस कारण सूत्रकार ने सोचा कि अलग अलग ही बनाएंगे। तो अलोन्त्य सूत्र का अर्थ होगा एक अल जो आदेश होंगे वो सारे अंत के अल के स्थान में होंगे। उसके बाद ङिच्चा ये जोड़ेंगे, तो इसका भी अर्थ ये होगा जो ङिद आदेश होगा वो अंत के अल के स्थान में ही होगा। तो सूत्र को दो करने का भी ये तात्पर्य है। हाँ? यहाँ संभव है कहाँ? अनेकालिषित् सर्वस्य इस सूत्र में अनेकाल आदेशः सर्वस्य स्थाने भवति, षिदादेशः सर्वस्य स्थाने भवति इति वक्तुं शक्यते। अत्र संदेहः न भवति। एकं सूत्रं यद्यपि तथापि निस्सन्देहमिदं सूत्रम्। परन्तु ङिदलोन्त्यस्य इत्यत्र यदि एकं सूत्रं कुर्मः तत्र सन्देहः स्यात्।
सन्देहः यथा न स्यात् इत्येवमर्थं खलु शास्त्रम्। शास्त्रस्य अध्ययनं किमर्थं क्रियते? सन्देहवारणं कर्तुं खलु। आम् सत्यं। यदि शास्त्रे एव सन्देहः तर्हि शास्त्रं किमर्थम् अध्येयम्? तथा च सूत्रस्य लक्षणम् अपि अस्ति खलु, अस्तो असन्देहः इति। असन्देहः। असन्देहः भवेत्। अतः सूत्रकारः किं करोति? अलोन्त्यस्य इति एकं सूत्रं शास्त्रे, तदनन्तरं निश्चयति पुनः। अवगतं वा? आं महोदय। यदि शक्यते एवं भवन्तः तेषामपि कुर्वन्तु। एकं प्रकरणं पूर्वं प्रकरणं गतमस्ति अथवा यानि प्रकरणानि गतानि सन्ति, एकैकं प्रकरणं स्वीकृत्य तथा एवं चिन्तनं कुर्वन्तु। एतत् सूत्रम् अस्य अनन्तरमेव किमर्थं पठितम् इति। कुर्वन्ति वा? प्रयत्नं करोमि। अवश्यं कुर्वन्तु। अनेकानि श्रवस्य। अत्र समापयामः, यतोहि अग्रिमं प्रकरणं किञ्चित् बृहद् वर्तते। इदानीं स्थान्यादेशभावः सम्पन्नः नास्ति। स्थान्यादेशभावः आदिष्टः, परन्तु स्थानिनः यः आदेशो भवति ते स्थानिधर्मं लभन्ते। तर्हि कथं लभन्ते, कुत्र कुत्र लभन्ते, कुत्र कुत्र न लभन्ते, किं किम् अंशं लभन्ते इति सर्वं तत्र अग्रे चर्च्यते। स्थानिवद् आदेशः अनल्विधौ इति कृत्वा अस्यैव प्रकरणस्य अवशिष्टो भागः सः। स्थानी षष्ठीस्थाने योग इत्यस्यैव अवशिष्टो भागः अनल्विधौ इति सर्वं। स्थानिवदादेशो अनल्विधौ। तत् पुनः पश्यामः अग्रिम बुधवासरे प्रायः। अत्र पश्यामः। धन्यवादः। सर्वेभ्यः राम राम।